रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी दयानस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः या विशुं गिरिशन्तहस्ते विवर्ष्यस्तवे शिवां गिरित्रतां कुरु माहि पुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयुक्ष्मगुंसुमना असत् अध्यवोचदति वक्ता प्रथमो दैव्यो विशत् अहेगुश्च सर्वाः वयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणौत बभ्रुः सुमङ्गलः ये क्षेमागुं रुद्रा अभितो दिक्षुश्रितां सहस्रशो वैशागुञ्जेणैमहे असभ्यो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपादशन्नतुषन्नुतहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीरुषे मधो ये अस्य सत्त्वादोऽहं तेभ्यो करन्नमः प्रमुञ्चतन्मनस्त्वमुभयोराग्नियोर्जा याश्च देवस्तनिषवः पराता भगवो वप अवदत्यधनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्यशल्यानामुखा शिवो नः सुमना भव विद्यं धनुःकपर्दिनो विशल्यो बाणवागुम्भुता अनेशन्नस्येषव आपुरस्य निषङ्गतिः या देवेतिर्मेनुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नादताय कृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिकीर्तन्वनो नेतिरस्मान् वृणक्तु विश्वतः अतो य इषुतिस्तवारे अस्मन्निदेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशान्तपदये नमो नमो वृक्षेभ्यो परिकेशेभ्यः पशूनां पदये नमो नमः सस्मिञ्जराय द्विषीमते पदीनां पदये नमो नमो बभ्रुषाय विव्याधिनेतानां पदये नमो नमो हरिकेशायोपवीतिने पुष्टानां पदये नमो नमो भवस्य हेत्यै जगतां पदये नमो नमो रुद्राय ददाविने क्षेत्राणां पदये नमो नमः सूताय अन्याय वनानां पदये नमो नमो रोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पदये नमो नमः उच्चये घोषाय ग्रन्थयते पद्मीनां पदये नमो नमः कृष्णवेदाय तावते सत्त्वनां पदये नमः नमः सहमानाय निव्याधिनाभ्याधिनीनां पदये नमो नमः प्रकुवाय निषङ्गिणे सेनानां पदये नमो नमो निषङ्गिण इषुतिमते तस्कराणां पदये नमो नमो पञ्चते परिवञ्चते स्थायूनां पदये नमो नमो निचेरते परिचराय यज्ञानां पदये नमो नमः सृडाविभ्यो जिगागुं सद्यो मुष्णतां पदये नमो नमोऽसि मध्यो रक्तञ्चरद्य प्रकृन्तानां पदये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पदये नमो नमः इषुमध्यो धन्वाविभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्यो विसृजभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावभ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नाभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्तगुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो प्राणेभ्यो प्राणपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो माद्याक्षुल्लभेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वभ्यश्च वो नमो नमो मृगयुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रुतिविष्टाय च नमो मेरुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृत्वरे च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्राय च शीघ्राय च नमः पूर्व्याय च वस्वन्याय
नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च पुत्र्याय च नमः सोम्याय च प्रतिसर्याय च नमो ज्ञाम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः शोम्याय चावसान्याय च नमो वन्याय च कक्षाय च नमः शवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूदिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे च वेषायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पद्याय च